पश्यामि। भवतः नाम किं? मम नाम पंडितः। किं जातं? मम उदरे बहु पीडा अस्ति। ह्यः किमपि अभक्ष्यं भक्षितवान्? आम्, अहं मित्रेण सह पानीपुरीं खादितवान्। तदैव अस्ति पीडा। वर्षाकाले एतादृशानि मास्तु भोः। आम्, अनन्तरं न खादामि, किन्तु इदानीं किमपि ददातु। आम्, एताः गुलिका स्वीकरोतु। किन्तु तासां क्रमः कः? प्रातःकाले एकां, मध्याह्ने एकां, रात्रौ च एकां गुलिकां खादतु। एतावत् दिनत्रयं यावत् करोतु, अनन्तरम् आगच्छतु। आम्, धन्यवादः, पुनर्मिलामः। भोः, मम शुल्कं न ददाति वा? क्षम्यतां, स्वीकरोतु। धन्यवादः, पुनर्मिलामः। पुनर्मिलामः। धन्यवादः। धन्यवादः।